श्रीमद्भगवद्गीता आरामध्यायम् अध्यात्मयोगः श्रीभगवानुवाच अनाश्रितकर्मफलम् कार्यम् कर्म, कर्म करोति या ससन्न्यासी च योगी च न निरग्निर्न चाक्रिया यं सन्न्यासमिति प्राहु योगं तं विद्धि पाण्ठव न ह्यसन्न्यस्तसङ्कल्पो योगी भवति कश्चन आरुरक्षोर्मुनेर्योगम् कर्म कारणमुच्यते योगारूढस्य तस्यैव चमकारणमुच्यते यदा हि नेन्द्रियार्थेषु न कर्मस्वनुषज्जते सर्वसङ्कल्पसन्न्यासी उद्धरेधात्मनात्मानम् आत्मानमवसाधयेत् आत्मैव ह्यात्मनो बन्धु आत्मैव रिपुनात्मना बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना चिता अनात्मनस्तु शत्रुत्वे वर्तेदात्मैव शत्रुव जिदात्मनप्रशान्तस्य परमात्मा समाहिता शीतोष्णः सुखदुःखेषु आत्मा कूडस्थो विजितेन्द्रिया युक्त इत्युच्यते योगी समलोष्टास्मकाञ्चन सुकृत् मित्रार्युदासीनम् मध्यस्थद्वेष्यबन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीदः सततम् आत्मानं रहसि स्थिता निराशीरपरिग्रह शुचौ देशे प्रतिष्ठाप्य तिरमासनमात्मना नाप्युच्छ्रितम् नादिनीजं चैलाचिनकुशोत्तरम् तत्रैगाग्रं मन कृत्वा यतचित्तेन्द्रियक्रिया उपविश्यासनेयुञ्ज उद्योगमात्मविशुद्धये समं कायशिरोग्रीवम् धारयन्न जलं स्थिरा सम्प्रेक्ष्य नासिगाग्रम् स्वम् दिशश्चानवलोकयन् प्रशान्दात्मा विगदभे ब्रह्मचारिव्रते स्थिता मनः संयम्यमच्चित्तो युक्त मत्परा युञ्जन्नेवं सदात्मानं योगी नियतमानसा शान्तिम् निर्वाणपरमा मत्संस्तामभिगच्छति नाद्य योगोऽस्ति न ना न स्वप्नशीलस्य जाग्रतो नैव चार्जुना युक्ताहारविहारस्य युक्तचेष्टस्य युक्ता कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते तदा यथा दीवो निवादस्थो ने सोमवास्मृता योगिनो यदचित्तस्य युञ्जतो योगमात्मना यत्रोपरमदे चित्तम् निरुद्धं योगसेवया यत्र चैवात्मनात्मानम् पश्यन्नात्मनि तुष्यति सुखमात्यन्तिगम् यत् बुद्धिग्राह्यमदीन्द्रियं वेत्ति यत्र न चैवायम् स्थिरश्चलति तत्त्वता लब्ध्वा चापरं लाभम् मन्यतेनाभिगम् तत यस्मिन् स्थितो न दुःखेन गुरुणा विचाल्यते तं विद्या दुःखसंयोग वियोगम् योगसञ्चितम् स निश्चयेन योक्तव्यो योगो चेतसा सङ्कल्पप्रभवान् कामाम् त्यक्त्वा सर्वानशेषता मनसैवेन्द्रियग्रामम् विनियम्य समन्तता शनैः शनैरुबरमेत् आत्मसंस्थं मन कृत्वा किञ्चिदपि चिन्तयेत् यतो एद, यतो निश्चरते मनश्चञ्चलमस्थिरम् तदस्ततो नियमेतदा आत्मन्येव वशं नयेत् प्रशान्तमनसंहेनम् योगिनं सुखमुत्तमम् वैदिशान्तरच ब्रह्मभूतमकल्मषम् युञ्जन्नेवं सदात्मानं योगी विगतकल्मषा सुखेन ब्रह्म संस्पर्श अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानम् सर्वभूतानि चात्मने ईक्षते योगयुक्तात्मा सर्वत्र समदर्शन यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि सजमेन प्रणश्यति सर्वभूतस्थितं मां भजत्येकत्वमास्तिता सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौ गम्येन सर्वत्र समं पश्यति योऽर्जुना सुखं वायति वा दुःखम् स योगी परमो मदा अर्जुन उवाच योऽयं योगस्त्वया प्रोक्त सामेन मधुसूदना एतस्याहं न पश्यामि चञ्चलत्वा स्थितिं स्थिरा चञ्चलं हिमलकृष्णा प्रमाभिबलवदृढम् तस्याहं निग्रहं मन्ये वायोरिवसु दुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहम् चलम् अभ्यासेन तु कौन्देय वैराग्येण च गृह्यते असंयदात्मना योगो दुष्प्राभा इति मे मती तु यतता शक्यो वाप्तुमुपायत अर्जुन उवाच अयदि श्रद्धयोपेदो योगाचलितमानसा अप्राप्य योगसंसिद्धिम् कां गतिम् कृष्ण गच्छति कच्छिन्नो भयविभ्रष्ट चिन्नाभमिव नश्यति अप्रदिष्ठो महाबाहो विमूढो ब्रह्मणपथे एदन्मे संशयम् कृष्णा चेत्तुमर्हस्य शेषता त्वदन्यसंशयस्यास्य चेत्तान चुपपद्यते श्रीभगवानुवाच पार्था नैवेहनामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत्कश्चेत् दुर्गतिं तादगच्छति प्राप्य पुण्यकृतां लोगानुषित्वा शाश्वती समा शुचीनां श्रीमदां गेहे योगभ्रष्टोङ्गभिजायते अथवा योगिनामेव कुले भवति धीमता एदद्धि दुर्लभतरम् लोके जन्म यदीदृशम् तत्र तम् बुद्धिसंयोगम् लभदे पौर्वदेकिगम् यददे च तदोभूय संसिद्धौ कुरुनन्दना पूर्वाभ्यासेन तेनैव ह्रियदेह्यवशोऽपि सा जिज्ञासुरपि योगस्य शब्दब्रह्मादिवर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्धकिल्पिषा अनेगजन्मसंसिद्ध संसिद्ध ततो याति पराङ्गदि तवभ्योऽभिगो योगी ज्ञानिभ्योऽपि मदोऽधिगा कर्मिभ्यश्चाधिगो योगी तस्माभियोगी भवार्जुना योगिनामपि सर्वेषाम् मद्गदेनान्तरात्मना श्रद्धावान् भजते यो मा समेयुक्ततमो मता इति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्ण अर्जुनसंवादे अध्यात्मयोगो नाम षष्टोऽध्यायसमाप्तः ॐ नमो भगवते वासुदेवाय